ॐ मदिमेधाम् मेधाम् मदिमेधाम् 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 मदि मेधाम् मदिमेधाम् मेधाम् मदिप्रजाम् प्रजाम् मदिमेधाम् मेधाम् मदिप्रजाम् मदिप्रजाम् प्रजाम् मदिप्रजाम् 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 मदि प्रजाम् मदिप्रजाम् प्रजाम् मय्यग्निरग्निर्मदि प्रजाम् प्रजाम् मय्यग्निः प्रजामिति प्रजाम् मय्यग्निरग्निर्मदि मय्यग्निस्तेजस्तेजोऽग्निर्मदि मय्यग्निस्तेजः अग्निस्तेजस्तेजोऽग्निरग्निस्तेजो दधातु दधातु तेजोऽग्निरग्निस्तेजो दधातु तेजो दधातु दधातु तेजस्तेजो दधातु मदि दधातु तेजस्तेजो दधातु मदि दधातु मदि दधातु दधातु मदि मेधाम् मेधाम् मदि दधातु दधातु मदि मेधाम् मदि मेधाम् मेधाम् मदि मेधाम् मदि मेधाम् मदि मेधाम् मदि मेधाम् मदि मेधाम् मेधाम् मदि प्रजाम् प्रजाम् मदि मेधाम् मेधाम् मदि प्रजाम् मदि प्रजाम् प्रजाम् मदि प्रजाम् मदि प्रजाम् मदि प्रजाम् मदि प्रजाम् मदि प्रजाम् प्रजाम् मदीन्द्र इन्द्रो मदि प्रजाम् प्रजाम् मदीन्द्रः प्रजामिति प्रजाम् मदीन्द्र इन्द्रो मदीन्द्र इन्द्रियमिन्द्रियमिन्द्रो मदीन्द्र इन्द्रियम् इन्द्र इन्द्रियमिन्द्रियमिन्द्र इन्द्रियम् दधातु दधात्विन्द्रियमिन्द्र इन्द्रियम् दधातु इन्द्रियम् दधातु दधात्विन्द्रियमिन्द्रियम् दधातु मदि दधात्विन्द्रियमिन्द्रियम् दधातु मदि दधातु मदि दधातु दधातु मदि मेधाम् मेधाम् मदि दधातु दधातु मदि मेधाम् मदि मेधाम् मेधाम् मदि मेधाम् मदि मेधाम् मदि मेधाम् मदि मेधाम् मदि मेधाम् मेधाम् मदि प्रजाम् प्रजाम् मदि मेधाम् मेधाम् मदि प्रजाम् मदि प्रजाम् प्रजाम् मदि प्रजाम् मदि प्रजाम् मदि प्रजाम् मदि प्रजाम् मदि प्रजाम् प्रजाम् मदि सूर्यः सूर्यो मदि प्रजाम् प्रजाम् मदि सूर्यः प्रजामिति प्रजाम् मदि सूर्यः सूर्यो मदि सूर्योऽभ्याजोऽभ्याजः सूर्यो मदि सूर्योऽभ्याजः सूर्योऽभ्याजोऽभ्याजः सूर्यः सूर्योऽभ्याजो दधातु दधातु भ्राजः सूर्यः सूर्योऽभ्याजो दधातु भ्राजो दधातु दधातु भ्राजो दधातु दधात्विति दधातु शतमानम् भवति शतायुः पुरुषः शतेन्द्रियमायुष्येवेन्द्रिये प्रतिष्ठितः।